सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। योगी वृद्धः च। पूर्वं कश्चन योगी आसीत्। सः 8 अपि सिद्धिः प्राप्य हिमालयात् आगत्य बहूनि अद्भुतकार्याणि प्रदर्शयन् जनेषु महत् आश्चर्यं जनयति स्म। जनाः तदीयानि कृत्यानि दृष्ट्वा प्रभाविताः सन्तः तस्मै फलादीनि अर्पयन्ति स्म, तं महात्मानं भावयन्ति स्म च। एतस्मात् तस्य योगिनः महान् सन्तोषः। अहं महायोगी अस्मि इति भावयन् सः कदाचित् तिरुवल्लिक्केणी प्रदेशम् आगतवान्। मार्गे तेन कश्चन विलक्षणः वृद्धः दृष्टः। सः वृद्धः भूमौ खननं कृत्वा एकं सस्यम् आरोपयन् आसीत्। मूलभागम् उपरि कृत्वा पर्णादियुक्तः भागः गर्ते निधाय मृत्तिकया तेन गर्तः पूरितः। ततः एकं रन्ध्रयुक्तं घटं स्वीकृत्य सः अनतिदूरस्थात् तटाकात् जले मज्जयित्वा सस्यं जलेन सेक्तुं प्रयत्नं कृतवान्। जनाः तं दृष्ट्वा हसितवन्तः। योगी तस्य समीपं गत्वा, भोः, त्वं किं मूर्खः? तव कार्यं सर्वं व्यर्थं ननु? किम् एतावदपि अजानन् अहो कीदृशः मूढमतिः त्वम् इति उक्तवान्। तदा सः वृद्धः मुखम् उन्नीय तं योगिनं सकृद् दृष्ट्वा अवदत्, अहो, भवान् खलु 8 सिद्धिः आप्तवान् योगीवर्यः, नमो भवते। लोके बहवः उत्तमाः मार्गाः सन्ति चेदपि भवान् तु क्षुल्लकसिद्धिप्रदर्शनेन जनान् वञ्चयन् कालं यापयति। किम् एतत् प्रशस्तं कार्यं स्यात्? भवतः कार्यात् अपि मम एतत् कार्यं वरम्। यतः मम कार्यं मूर्खतापूर्णं स्यात् चेदपि कस्यापि हानिकरं तु नास्ति, भवतः कार्यम् इव इति। एतस्य श्रवणात् सः योगी आश्चर्येण स्तब्धः। सः चिन्तितवान्, अहं बहुत्र अटित्वा एताः सिद्धिः प्राप्तवान्, किन्तु मया क्रियमाणम् एतत् सर्वं रन्ध्रयुतेन घटेन क्रियमाणं जलसेचनम् इव किं व्यर्थम् एव। एषः मम नेत्रे उन्मीलितवान्, अतः एषः सामान्यः न, मम गुरुः एव अयम् इति। ततः सः झटिति तस्य वृद्धस्य पादौ गृहीत्वा साष्टाङ्गनमस्कारं कृत्वा, महात्मन्, मां तव शिष्यत्वेन स्वीकुरु कृपया इति प्रार्थितवान्। तदीयां प्रार्थनां पुरस्कुर्वन् सः वृद्धः तदानीमेव तं योगिनं शिष्यत्वेन अङ्गीकृतवान्। ततः तौ उभौ अपि भगवतः विष्णोः सेवायां मग्नौ जातौ। सः वृद्धः एव पेयाल्वार् इति ख्यातः। तस्य शिष्यः तिरुमलिसै आल्वार् इति विख्यातः अभवत्। 12 आल्वरेषु अन्यतमौ स्तः तौ।